ओम श्री गणेशाय नमः। ओम श्री सांब सदा शिवाय नमः। अथ श्री शिव अष्टोत्तर शतनामावली स्तोत्रम् विनियोगः। ओम अस्य श्री शिव अष्टोत्तर शतनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुभ छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधनवा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। इति श्री शिव अष्टोत्तर शतनामावली स्तोत्रम्। ओम श्री सांब सदा शिवाय नमः। अथ श्री शिव अष्टोत्तर शतनामावली स्तोत्रम् विनियोगः। ओम अस्य श्री शिव अष्टोत्तर शतनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुभ छन्दः।
श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ॐ अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमालामन्त्रस्य नारायण ऋषिः अनुष्टुप्छन्दः श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं
योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्रीसाम्ब सदाशिवाय नमः। श्रीविष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ॐ अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमालामन्त्रस्य नारायण ऋषिः अनुष्टुप्छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दी नीललोहितः
शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधनवा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुधन्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ओम अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुभ छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः
भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ॐ अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमालामन्त्रस्य नारायण ऋषिः अनुष्टुप् श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः
पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ओम अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुभ छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन
जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुर अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ॐ अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमालामन्त्रस्य नारायण ऋषिः अनुष्टुप्छन्दः श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधनवा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः
भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदा शिवाय नमः। अथ श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। विनियोगः। ॐ अस्य श्री शिव अष्टोत्तरशतनाम स्तोत्रमालामन्त्रस्य नारायण ऋषिः अनुष्टुप्-छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथम्। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तरशतनामावलीस्तोत्रम्। ॐ श्री सांब सदाशिवाय नमः। अथ श्री शिव अष्टोत्तर
शतनामावलीस्तोत्रम् विनियोगः। ॐ अस्य श्री शिव अष्टोत्तर शतनाम स्तोत्रमाला मन्त्रस्य नारायण ऋषिः अनुष्टुभ छन्दः। श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः। श्री सांब सदाशिव प्रीत्यर्थे पाठे विनियोगः। अथ ध्यानम्। शान्ताकारं शिखरशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं। श्री सांब सदाशिवाय नमः। श्री विष्णुरुवाच ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्ष्यः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टो अम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वत्रिलोकेशस्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्ष्यः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नघः भुजङ्गभूषणो गर्भो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खड्गपरशुर अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तभिदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रभिदव्यक्तो सहस्राक्ष सहस्रपात् अपवर्गप्रदोऽनन्त तारकः परमेश्वरः अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इति श्री शिव अष्टोत्तर शतनामावली स्तोत्रम्।